श्रीमद्भागवत महापुराणं प्रथमस्कन्धं त्रयोदशोऽध्यायम्। सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाधास्तिनपुरं तया वाप्तविभित्सितः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहौत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासनपरिग्रहं तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम् युधिष्ठिर उवाच अपि स्मरथनो युष्मत् पक्षच्छाया समेधितान् विपद्गणात् विषाग्न्यादेः मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वः चरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवताः तीर्थभूता स्वयं विभो तीर्थी कुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता अपि नः सुहृदस्तात बान्धवाः कृष्णदेवताः दृष्टा श्रुता वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितम् नावेदयत् स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डम् यथावत् अघकारिषु यावद्दधारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालापैः मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरयाग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोः जीविताशा यया भवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससीव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यः स्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचीं दिशं यातु स्वैरज्ञातगतिर्भवान् इतोर्वाक् प्रायशः कालः पुंसां गुणविकर्षणः
एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीडः छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वातिल गो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणे क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुः स भार्यया आशंसमानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः पितृव्यौ क्व गतावितः सूतौ उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभोः पादावनुस्मरन् सञ्जय उवाच नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दन गान्धार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेदगतिं पित्रोः भगवन् क्व गतावितः अम्बा वा हतपुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तमः नारद उवाच मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपालायस्येमे वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोताः तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुः स्यातां तथैवेषेच्छया नृणां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाताः कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनम् तदिदं भगवान् राजन् एक आत्मात्मनां स्वदृक् अन्तरो अनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषां निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयमवेक्षध्वं भवेत् यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणाम् आश्रमं गतः स्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीन् यथाविधि अभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः
प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्धकरणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवा भूः संन्यस्ताखिलकर्मणः स वा अद्यतनात्राजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिस्थिता पतिं साध्वी तमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्तातीर्थनिषेवकः इत्युक्त्वा तारुहत् स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः। ओं तत्सत् इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे नैमिषीयोपाख्याने 13 त्रयोदशोऽध्यायः।